द्वितीयस्कन्धः अथ द्वाविंशोऽध्यायः 22nd chapter from sloka 1. मैत्रेय उवाच एवम् आविष्कृताशेष गुणकर्मोदयो मुनिम् सव्रीड इव तं सम्राट् उपारतमुवाचः मैत्रेय उवाच एवं आविष्कृताशेष गुणकर्मोदयो मुनिः सव्रीड इव तं सम्राट् उपारतमुवाचः। मनुरुवाच ब्रह्मा सृजत्स्वमुखतः विश्वान् आत्मपरीप्सया छन्दोमयस्तपो विद्या योगयुक्तानलम्पटान् तत्राणायासु जच्चास्मान् दोसहस्रात् सहस्रपात् हृदयं तस्य हि ब्रह्म क्षत्रमङ्गं प्रचक्षते तत्राणायासु जच्चास्मान् दोसहस्रात् सहस्रपादे हृदयं तस्य हि ब्रह्म क्षत्रमङ्गं प्रचक्षते। अतो हि अन्योन्यमात्मानम् ब्रह्म क्षत्र च रक्षतः रक्षति स्म व्ययो देवः स यः सदसदात्मकः तव सन्दर्शनादेव छिन्नादे सर्वसंशयाः यस्त्वयं भगवान् प्रीत्या धर्ममाहरिरक्षिषोः तव सन्दर्शनादेव छिन्ना मे सर्वसंशयाः यत्स्वयं भगवान् प्रीत्या धर्ममाग निरक्षिषोः दिष्ट्या मे भगवान् दृष्टः
निर्कर्षो यो कृतात्मना दिष्ट्या पादरजस्पृष्टम् शीर्ष्णामे भवतः शिवम् दिष्ट्या त्वयानुसिष्टोऽहम् दृष्ट्या स्वयानुशिष्टोऽहम् दृष्ट्या स्वयानुशिष्टोऽहम् कृतश्चानुग्रहो महान् हृदश्चानुगृहो महान् हृदश्चानुगृहो महान् अपावृतैः कर्णरन्ध्रैः अपावृतैः कर्णरत्रैः अपावृतैः कर्णरत्रैः जुष्टादिष्ट्योषतीर्गिरः दुष्टादिष्ट्यो तीर्गिरः दुष्टादिष्ट्योषतीर्गिरः दिष्ट्या स्वयानुशिष्टोऽहम् कृतश्चानुग्रहो मगान् अपावृतैः कर्णरत्रैः दुष्टादिष्ट्योषतीर्गिरः स भवान् दुहितृस्नेह परिक्लिष्टात्मनो मम होतुमर्हसि दीनस्य द्रावितं कृपया मुने प्रियव्रतोत्तानपदोः प्रियव्रतोत्तानपदोः स्वसेयं दुहिता मम स्वसेयं दुःखिता मम अन्विच्छति पतिं युक्तम् अन्विच्छति पदिं युक्तम् वयशीलगुणादिभिः वयशीलगुणादिभिः प्रियव्रतोत्तानपदोः स्वमेयं दुःखिता मम स्वसेयं दुःखिता मम अन्विच्छति पदिं युक्तम् वयशीलगुणादिभिः यदा तु भवतः शील सुखरूपवयो गुणान् अशनो नारदानेषाम् त्वय्यासीत् कृतनिश्चया तत्प्रतीच द्विजाग्रे माम् तत्प्रदीच्य द्विजाप्ये माम् श्रद्धयोपहृता मया श्रद्धयोपरदा मया सर्वात्मनानुरूपां ते सर्वात्मनानुरूपां ते गृहमेधिषु कर्मसु गमेदिषु कर्मसु तत्प्रदीच्य द्विजाग्रे माम् श्रद्धयोपरदा मया सर्वात्मनानुरूपां ते
ऋगमेदिषु कर्मसु उद्यतस्य हि कामस्य प्रतिवादो न शस्यते अपि निर्मुक्तसङ्गस्य कामरक्तस्य किं पुनः य उद्यतमनादृत्य यौद्यदमनादृत्य कीनाशम् अभियाचते कीनाशम् अभियाचते क्षीयते तद्यशः पीतम् क्षीयते तत्यशः पीदम् मानश्चावज्ञया हतः मानश्चावज्ञया हतः य उद्यतमनादृत्य कीनाशम् अभियाचते क्षीयते तत्यशः पीदम् मानश्चावज्ञया हतः अहं त्वा शृणवं विद्वन् गाहार्तं समुद्यतम् अतस्त्वम् उपकुर्वाणः रत्तां प्रतिगृहाण मे ऋषिरुवाच ऋषिरुवाच बाडमित्वोडुकामोऽहम् बाडमुत्मोडुकामोऽहम् अप्रत्ता च तवात्मजा अप्रत्ता च तवात्मजा आवयोरनुरूपोऽसौ आवयोरनुरूपोऽसौ आद्यो वैवाहिको विधिः आद्यो वैवाहिको विधिः ऋषिरुवाच बाडमुत्वोडुकामोऽहम् अप्रत्ता च तवात्मजा आवयोरनुरूपोऽसौ आद्यो वैवाहिको विधिः कामः स भूया नरदेवते स्याः पुत्र्या समाम्नाय विधौ प्रतीतः स एव ते तनया नाद्रियेत स्वयैव कान्त्या क्षिपति विवस्वियम् हर्म्यपृष्ठे क्वनदङ्घ्रिशोभाम् मध्यपृष्ठे स्वनदङ्घ्रिशोभाम् हर्म्यपृष्ठे स्वनदङ्घ्रिशोभाम् क्वनदङ्घ्रिशोभाम् स्वनदङ्घ्रिशोभाम्
विक्रीडतीं कन्दुकविह्वलाक्षीम् विक्रीडतीं कन्दुकविह्वलाक्षीं विक्रीडतीं कन्दुकविह्वलाक्षीं विश्वावसुर्यपतत् स्वाद्विमानात् विलोक्य सम्मोहविमूढचेताः विश्वावसूर्यपदत्वात्विमानात् विलोक्य सम्मोहविमूढचेदाः विश्वावसूर्यपदत्वात्विमानात् विलोक्य सम्मोहविमूढचेदाः यामर्यपृष्ठे स्वनङ्कृशोभा वनदङ्घ्रिशोभाम् स्वामर्यपृष्ठे स्वनदङ्घ्रिशोभां विक्रीडतीं कन्दुकविह्वलाक्षीं विश्वावसुर्यपतत् स्वाद्विमानात् विश्वावसुर्यपतत्वात्विमानाद् विलोक्य सम्मोहविमूढचेताः तां प्रार्थयन्तीं लललाललामम् असेवितश्रीचरणैरदृष्टाम् वत्स मनोरुच्चपदस्वसारम् तो नानुमन्येत बुधोऽभियाताम् अतो भजिष्ये समयेन साध्वी अतो भजिष्ये समयेन साध्वीम् अतो भजिष्ये समयेन साध्वीम् यावत् तेजो बिभ्रियात् आत्मनो मे यावत्तेजो बिभ्रयात् आत्मनो मे यावत्तेजो बिभ्रयात् आत्मनो मे अतो धर्मान् पारमहंस्य मुख्यान् तो धर्मान् पारमहंस्य मुख्यान् अतो धर्मान् पारमहंस्य मुख्यान् शुक्लः प्रोक्तान् बहुमन्ये विहिंस्रान् शुक्लप्रोक्तान् बहुमन्ये विहिंस्रान् शुक्लप्रोक्तान् बहुमन्ये विहिंस्रान् अतो भविष्ये समयेन साध्वीम् यावत्तेजो विभ्रयात् आत्मनो मे अतो धर्मान् पारमहंस्य मुख्यान् शुक्लप्रोक्तान् बहुमन्ये विहिंस्रान् यतो भवद्विश्वमिदं विचित्रम् संस्थास्यते यत्र च वावतिष्ठते प्रजापतीनां पतिरेष मह्यम् परं प्रमाणं भगवान् अनन्तः श्री हरये नमः।